बद्रीनाथाष्टकम् भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबद्रीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबद्रीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहम्। शत्रुदासीनमित्राणां
सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबदरीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबदरीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबदरीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबदरीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबदरीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबदरीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबदरीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबदरीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबदरीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबदरीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबदरीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबदरीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबदरीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबदरीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं
श्रीबद्रीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबद्रीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबद्रीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबद्रीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबद्रीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबद्रीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबद्रीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबद्रीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबद्रीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत्
सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबदरीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबदरीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबदरीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबदरीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबदरीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबदरीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबदरीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबदरीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबदरीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबदरीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबदरीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबदरीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबदरीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबदरीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं
श्रीबदरीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबदरीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबदरीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबदरीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबदरीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबदरीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबदरीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबदरीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकं लोकत्रयविधातारं श्रीबदरीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहं भवाब्धिपारकर्तारं श्रीबदरीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबदरीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबदरीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबदरीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबदरीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबदरीशं नमाम्यहम्। तापत्रयहरं साक्षात्
शान्तिपुष्टिबलप्रदम् परमानन्ददातारम् श्रीबदरीशं नमाम्यहम्। सद्यः पापक्षयकरम् सद्यः कैवल्यदायकम् लोकत्रयविधातारम् श्रीबदरीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहम् भवाब्धिपारकर्तारम् श्रीबदरीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबदरीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबदरीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबदरीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबदरीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः स शान्तिं लभते पराम्। भूवैकुण्ठकृतं वासं देवदेवं जगत्पतिं चतुर्वर्गप्रदातारं श्रीबदरीशं नमाम्यहम्। तापत्रयहरं साक्षात् शान्तिपुष्टिबलप्रदं परमानन्ददातारं श्रीबदरीशं नमाम्यहम्। सद्यः पापक्षयकरं सद्यः कैवल्यदायकम् लोकत्रयविधातारम् श्रीबदरीशं नमाम्यहम्। भक्तवाञ्छाकल्पतरुं करुणारसविग्रहम् भवाब्धिपारकर्तारम् श्रीबदरीशं नमाम्यहम्। सर्वदेवस्तुतं शश्वत् सर्वतीर्थास्पदं विभुं लीलयोपात्तवपुषं श्रीबदरीशं नमाम्यहम्। अनादिनिधनं कालं भीमयमच्युतं सर्वाश्चर्यमयं देवं श्रीबदरीशं नमाम्यहम्। गन्धमादनकूटस्थं नरनारायणात्मकं बदरीखण्डमध्यस्थं श्रीबदरीशं नमाम्यहम्। शत्रुदासीनमित्राणां सर्वज्ञं समदर्शिनं ब्रह्मानन्दचिदाभासं श्रीबदरीशं नमाम्यहम्। श्रीबद्रीशाष्टकमिदं यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः
स शान्तिं लभते पराम्। श्रीबद्रीनाथाष्टकम्। श्रीबद्रीनारायणार्पणमस्तु।